नमः श्री चंडिकायै अष्टमोऽध्यायः। ओम अरुणां करुणातरंगिताक्षीं धुतपाशाङ्कुशपुष्पबाणचापाम् अनिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ओम अष्टमातृका सहितायै रक्ताक्षी देव्यै नमः। ओम ऋषिरुवाच चंडे च निहते दैत्ये मुंडे च निविनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणस्यक्ति ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी शक्ति गरुडोपरि संस्थिता शङ्खचक्रगदासाङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः सा प्याययौ तत्र वाराहीं बिभ्रती तनुं नारसिंही नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तद्धैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्तिस्तथैव सा ततः परिव्रतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिकाशक्तिरत्युग्रा पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावतिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छदा बलावलेपाद्धते भवन्तो युद्धकाङ्क्षिणः तथा गच्छत तृप्यन्तु मच्चिवाः पिसितेन वः यतो नियुक्तो दौत्येन तया देव्या शिव स्वयं शिवदूतीति लोकेऽस्मिन् स्थतः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुराः अमर्षापूरिता जग्मु यतः कात्यायनी स्थिताः ततः प्रथममेवाग्रे शरशक्त्युष्टिवृष्टिभिः वनश्रुद्धतामर्ष स्थां देवी ममरारयः सा च तान् प्रहितान् भारान् दैत्यान् जगान कौमारी तदा शक्त्यातिकोपना ऐन्द्रीकुलीशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः कृद्वां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्रा गक्षतवक्षसः वाराहमूर्त्यान्यपतं चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही च राजौ नादापूर्णदिगन्तरा चण्डाट्टहासैरसुरा शिवदूत्यभिदूषिताः हेतुः पृथिव्यां पतितां स्थांश्चका दादसा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विधै नेसुर्देवारिसैनिकाः पलाय न परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्तस्य शरीरतः समुत्पतति मेदिन्यां पत्रमानो महासुरः युधे स गदापाणि इन्द्रशक्त्या महासुरः ततश्चैन्द्रीन् स्ववज्रेण रक्तबीजमताडयत् कुलिसेनाहतस्यासु बहुसुस्रावकुशोणितं समुत्तस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तप्य शरीराद्धक्तबिन्दवः तावन्तः पुरुषा जाता स्तद्वीर्यबलविक्रमाः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवा समा मातृभिरत्युगशस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषा ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेण विजघानः गदया ताडयामास ऐन्द्रीता मसुरेश्वरं वैष्णवी चक्रभिन्नस्य विधिरस्रावसम्भवैः सहस्रसो जगद्वाप्तं माहेश्वरीति शूलेन रक्तबीजं महासुरं स चापि गदया दैत्य सर्वा एवाहनत्पृथक् मातृः कोप समाविष्टो रक्तबीजा महासुरः तस्य हतस्य बहुधा शक्ति शूलाधिभिर्भुवि पपातयो वै रक्तौघ
ते वासनं शतसोऽसुराः तैश्चासुरासुरसुम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजगुरुत्तमं तान् विषण्णान् सुरान् दृष्टा चण्डिका प्राह सत्वरम् उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मत्स्यस्त्रपातसम्भूतान् रक्तबिन्दुस्माहासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगितान् भक्षयन्ती चररणे गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापातोल्मिकामपि तस्याः तस्य देहत्तु बहु सुस्रावशोणितं यतस्तत्तस्तवक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्धतायेप्स्य रक्तपातान् महासुराः तांश्चकादाध चामुण्डा अपौ तस्य च शोणितं देवी शूलेन वज्रेण भानैरसिभिर्वृष्टिभिः जघानरक्तबीजं तं चामुण्डा पीतशोणितं न पपात महीपृष्ठे शस्त्रसङ्गसमाहतः नीरश्च महीपाला रक्तबीजो महासुरः ततस्ते हर्षमतुला मा पुस्त्रिदशा नृपा तेषां मातृगणो जातो ननर्तास्मृङ्बदोद्धतः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्त्रे देवी महात्म्ये रक्तबीजपदो नाम अष्टमोऽध्यायः समाप्तः। ओम नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मृताम् ओम सांगायै सपरिवारायै सवाहनायै सायुधायै तगृतम् इक्षुकण्डं निवेदयं नमः समर्पयामि। ओम नमः श्रीचण्डिकायै स्वाहा। ओम अतः नवमाध्यायः निशुम्भवधः। ओम श्री नमः श्रीचण्डिकायै बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशोचवरदां निजबाहुदण्डैः बिभ्राणमिन्दुसकलाभरणं त्रिनेत्रमर्दाम्बिके समनिशं वपुराश्रयामि। ओम वाग्भवबीजाधिष्ठात्रै महाकाल्यै नमः। ओम राजोवाच विचित्रमिदमाख्यातं भगवान् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवदाश्रितं भूयाश्चेत्याम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ओम ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भाशुरो निशुम्भश्चहत्तेष्वन्येषु चाहने हन्यमानं महासैन्यं विलोक्य मर्षमुद्वहन् अभ्यदान् वह्निशुम्भोद मुख्यया सुरसेनया तस्याग्रतास्तदा हृष्टे पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्यः शुम्भो विश्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासी देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः चिच्छेदास्तान् शरांस्ताभ्यां चण्डिकाशस्तामप्यस्य द्विधा चक्रेणाभिमुखागतां कोपाद्मातो निशुम्भोद शूलं जग्राहदानवः आयान्तां मुष्टिपातेन देवी तच्छाप्यचूर्णयत् आविध्याद गदां सोऽपि चिक्षेपचण्डिकां प्रति सापि देव्या स्त्रीशूलेन भिन्ना भस्मत्वमागता ततः परशु हस्तन्त मायन्तं दैत्यपुङ्गवम् आहत्य देवी भाणौघै रपातयत भूतले तस्मिन्नन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातार्तीव संक्रुद्धः प्रयायौ हन्तुमम्बिकां सरदस्तदा शुच्यै गृहीता परमायुधैः भुजैरष्टाभिरतुल्यै स्वाप्याशेषं भवो नवः पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिनां ततः सिंहो महानादैस्त्याजितेभमहामदैः पुरयामास गगनं गान्तदैव दिशो दश ततः काली समुत्सृत्य गगनं क्ष्मौ मताडयतु कराभ्यां तन्निनादेन प्राक्स्वन्नास्ते तिरोहिताः अट्टाटहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेस्तु शुम्भकोपं परं ययौ दुरात्मं तिष्ठ तिष्ठेति व्याजहाराम्बिका यदा
तदा जयेत्यभिहितं देवै राकाशः संस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता महोल्कयां सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनि स्वनो घोरो जिता वा नवनीपते शुम्भमुक्तान् शरान् देवी शुम्भस्तत्प्रहितान् शरान् चिच्छेदस्वशरै शूले नाभिजगानतम् आजघानशरैर्देवीं कालीं केसरीं तदा पुनश्चक्रत्व बाहुना मयुतं तनुजेश्वरः चक्रायुतेन दितिजा श्चादयामासचण्डिकां ततो भगवती कृता दुर्गा दुर्गातिनाशिनी चिच्छेदत्तानि चक्राणि स्वशरैः सायं काश्चतान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैहन्तुं दैत्यसेना समावृतः खड्गेन सितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भमरिमर्दनं हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदया निस्सतो परः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेदखड्गेन ततो सावपतभुवि ततश्चिंहश्चक्रा दोग्रदंष्टाक्षुण शिरोधरान् असुरांस्तांस्तदा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषु महासुराः ब्रह्मणी मन्त्रपूतेन तोये नान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तदा परे वाराही तुण्डघातेन केचिचूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादानवाः कृताः वज्रेण चैन्द्रीहस्ताग्र विमुक्तेन तदा भरे केचिद्दिन्वेषु रसुराः केचिन्नष्टा महाहवात् भक्तिताश्चापरे काले शिवदूती मृगाधिपैः इति श्रीमार्कण्डेय पुराणे सावर्णिकामन्वन्तरे देवी महात्म्ये शुम्भवदो नाम नवमोऽध्यायः सम्पूर्णः। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मृतां ओं सांगायै सपरिवारायै सवाहनायै सायुधायै वाग्बीजाधिष्ठात्रायै महाकाल्यै सकृतं कूष्माखण्डं इक्षुखण्डं समर्पयामि स्वाहा। नमः श्रीचण्डिकायै स्वाहा। ओं ऋषिरुवाच विशुम्भं निहतं दृष्ट्या भ्रातरं प्राणसंमितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलाबलेपादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे प्रतिमानिनी। ओं देव्युवाच एकैवाहं जगत्यत्र द्वितीयाका ममापर पश्यैता दुष्टमय्येव निसन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्मणी प्रमुखालयं तस्या देव्यास्तनौ जग्मुर्रेकैवासीत्ताम्बिकाः। ॐ देव्युवाच अहं विभूत्या बहुभिर्हरूपैर्यदास्थिता तत्थं हृतं मयैकैव तिष्ठां याजौ स्थिरो भव। ॐ ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं शरवशेषितैः शस्त्रैस्तदास्त्रैस्तैव दारुणैः तयोर्युतम् अभूद्भूय सर्वलोकभयङ्करं दिव्यान्यस्त्राणि शतसो मुमुचेयान्यथाम्बिका बभञ्जतानि दैत्रेन्द्र पत्रतीघातकर्तृभिः मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्र हुङ्कारोच्चारणादिभिः ततः सरस्वतैर्देवी माच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्र तदा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुमतु अभ्यधावत तां देवीं दैत्यानामधिपेश्वरः तस्या पतत एवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चर्म चार्करामलं हताश्वस्तथा दैत्या छिन्नधन्वा विसारदिः
जग्राहामुद्गरं घोरमम्बिका निधनोद्यतः चिच्चेदापत तस्य मुद्गरं निशितैश्वरैः तदाशिसोऽभ्यदावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयतु तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेवत्थदोत्सितः उत्पत्य च प्रगृह्योच्चै देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधेतेन चण्डिका नियुद्धं खे तदा दैत्याश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धा मुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पाट्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यमवेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यदिनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सगतासु स्पपातोर्व्यां देवी शूलाग्रवीक्षितः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्वास्त्वमतीवाप निर्मलं च भवन्नभः उत्पातमेघासोल्काये प्रागासंस्ते समं युयुः सरितो मार्ग वाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुन्निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयंस्तदैवान्ये नृण्डुतुश्चापरोगणाः वपुः पुण्यस्तदा वाता सुप्रभो भूद्दिवाकरः जज्वलुश्चाग्नयश्च शान्ता दिग्जनितस्वनाः इति श्रीमार्कण्डेय महापुराणे सावन्तिके मन्वन्तरे देवी महात्म्ये शुम्भवतो नाम दशमोऽध्यायः सम्पूर्णः। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मृताम् ॐ सांगायै सपरिवारायै सवाहनायै सायुधायै सिंहवाहनायै त्रिशूलपाशधारिण्यै सकृतं मातुलुङ्गफलं निवेदनं श्री समर्पयामि। ओं नमः श्री चण्डिकायै नमः स्वाहा। ओं भालारविद्युति बिन्दुकिरीटां तुङ्गकुचां नयनत्रयं युक्तां स्वेरमुखीं वरदां कुशभासाभीतिकरां प्रभजे भुवनेशीं। ओं सर्वनारायण्यै नमः। ओं ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्तां कात्यायनीं तुष्टु इष्टलाभा विका शिवक्त्राब्धनि विकासिताशाः देवी प्रसन्नाति हरे प्रसीद प्रसीद मातर्जगतो किलस्य प्रसीद विश्वेश्वरी पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्य मेका महीस्वरूपेण यतस्थितापि अपां स्वरूपस्थितया त्वयैता दाप्यायते कृतमलङ्घ्यवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमास्य माया सम्मोहितं देवी समस्तमेत त्वं वै प्रसन्ना भूमुक्तिहेतुः त्वयैकया पूरितमम्भ यैतत्काते स्तुति स्तव्यपरापरोक्तिः सर्वभूता यदा देवी भुक्तिमुक्तिप्रदायिनी त्वं स्तुतास्तुतये का वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोस्तुते काष्ठाकलादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणी नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागतदीनार्थपरित्राणपरायणे सर्वस्यातिहरे देवी नारायणि नमोस्तुते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणी कोशाम्भक्षरिके देवी नारायणी नमोस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणी नमोस्तुते ओं ऐं ब्लीं नमः शङ्खचक्रागदाशाङ्ग गृहीतपरमायुधे प्रसीद वैष्णवीरूपे नारायणी नमोस्तुते गृहीतो गृमः चक्रे दंष्टोद्धृत वसुन्धरे वराहरूपिणी शिवे नारायणी नमोस्तुते नृसिंहरूपेणोग्रेण
हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसंहिते नारायणी नमोऽस्तुते किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्री नारायणी नमोऽस्तुते शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणी नमोऽस्तुते दुष्टाकरालवदने शिरोमालाविभूषणे चामुण्डे मुण्डमदने नारायणी नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टि स्वदे ध्रुवे महारात्रि महामाये नारायणी नमोऽस्तुते मेधे सरस्वती वरे भूतिभाभ्रवितामसि नीते त्वं प्रसीदेशे नारायणी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पादुना सर्वभूतेभ्यः कात्यायनी नमोऽस्तुते ज्वालाकराळमत्युग्र मशेषासुरसूदनं त्रिशूलं पातु नो भीधेर्भद्रकाली नमोऽस्तुते हिनस्ति दैत्य तेजांसि स्वरेना पूर्वया जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानि वा आसुरा स्वग्रा सापं खचित्तस्ते करोज्ज्वलाः शुभय खड्गो भवत्यण्डिके त्वां नता वयं रोगानशेषा नपहंसि तुष्टा ददासि कामन् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताह्याश्रयतां प्रियान्ति एतत्कृतं यत्कधनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैरनेकैर्बहु धात्ममूर्तिं कृत्वाम्बिके तत्र करोति कार्या विद्यासु शास्त्रेषु विवेकदीपि व्याध्येषु वाक्येषु चकात्वदन्या मम त्वग्गर्ते तिमहान्धकारे विभ्रामयत्येत दत्तीव विश्वं रक्षांसि यत्र ग्रविष्याश्च नागाः यत्रारयो दस्यु बलानि यत्र दावानलो यत्र धाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नोरिभीतेः नित्यं यथा सुरवधा धुनैव सद्यः पापानि सर्वजगतां प्रसमां नयासु उत्पातपाज जनिताश्च मोहोपसर्गान् प्रणतानां प्रसीदत्वं देवी विश्वातिहारिणी त्रैलोक्यवाग्नि मीढ्ये लोकानां वरदा भवा ओं देव्युवाच वरदाहं सुरगणा वरं यं मनसेच्छदा तं वृणीध्वं प्रयच्छामि जगतामुपकारकं देव्युवाच सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्यैर्विनाशनं मलि देव्युवाच इंकोटि वैवस्वतेऽन्तरे प्राप्तेष्ठाविंशतितमे युगे शुम्भो निशुम्भश्चैवान्याम् उत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोधा गर्भसम्भवा ततस्त्यो नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वै प्रचित्तांश्च दानवान् भक्षयन्ताश्च तानुग्रान् वै प्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमाः ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः तुमन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्या मनावृष्ट्यामनम्भसि मुनिभिः संस्मृता भूमौ सम्भविष्याम्ययो निजा ततश्शतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजा शताक्षीनिति मां ततः ततोऽहमखिलं लोकामात्मदेहसमुद्भवैः भरिष्यामि सुराशाक्तैः रावृष्णे प्राणधारकैः शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदाभिं रूपं कृत्वा हिमाचले रक्षांसि क्षययिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोषन्त्यानम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्येय षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं भ्रामरीति च मां लोकास्तदा स्तोषन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्सा भविष्यति तथा तदावतीर्याहं करिष्याम्यर्सं संशयम् इति मार्कण्डमहापुराणे सामान्यमन्वत्रे देवीमहात्म्ये देवी कृतनारायणे स्तुतिर्नाम एकादशोऽध्यायः समाप्तः। ओं नमो देव्यै महादेव्यै
శివాయై సతతం నమః నమః ప్రకృత్యై భద్రాయై నియతాః ప్రణతాస్మృతాం ఓం సాంగాయై సపరివారాయై సవాహనాయై సాయుధాయై సనారాయణ్యైః సఘృతం దాడిమీ ఫలం నివేదనం సమర్పయామి. ఓం నమః శ్రీ చండికాయై నమః స్వాహా.